श्रीगोदास्तुतिः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्या साक्षात् क्षमाम् करुणया कमलामिवान्याम् गोदामनन्यशरणः शरणम् प्रपद्ये। श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्या साक्षात् क्षमाम् करुणया कमलामिवान्याम् गोदामनन्यशरणः शरणम् प्रपद्ये। वैदेशिकश्रुतिगिरामपि भूयसीनाम् वर्णेषु मातिमहिमा महिमादृशाम् ते इत्थम् विदम् तमपि माम् सहसैव गोदे। मौनद्रुहो मुकरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसः श्रवणयोरमृतायमानाम् तुल्याम् त्वदीयमणिनोपुरसिञ्चितानाम् गोदे त्वमेव जननि त्वदभीष्टवार्हा। वाचम् प्रसन्न मधुराम् मम संविधेहि कृष्णान्वयेन दधतीम् यमुनानुभावम् तीर्थैर्यदा वदवगाख्य सरस्वतीम् ते गोदे विकस्वरधियाम् भवती कटाक्षात्। वाचः स्फुरन्ति मकरन्दमुचः कवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितम् नियमितस्तव मौलिधाम्ना। तन्द्रीनिनादमधुरैश्च गिराम् निकुम्भैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचाम् प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात्। गोदापि देवि कमितुर्ननु नर्मदासि वल्मीकतः श्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः। गोदे किमद्भुतमिदम् यदमी स्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुम् तव प्रियतमम् भवतीव गोदे। भक्तिन्निजाम् प्रणयभावनया गृणन्तः उच्चावशैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयम् गुरवस्त्वदीयाः। मातः समुत्थितवतीमधिविष्णुचित्तम् विश्वोपजीव्यममृतम् वचसा दुहाना तापच्छिदम् हिमरुचेरिव मूर्तिमन्या सन्तः पयोधिदुहितुः सहजाम् विदुस्त्वाम् तातस्तु ते मधुभितस्तुतिलेशवश्यात् कर्णामृतैः श्रुतिशतैरनवाप्तपूर्वम् त्वन्मौलिगन्धसुभगामुपहृत्य माला लेभे महत्तरपदानुगुणम् प्रसादम् दिग्दक्षिणापि परिपक्त्रिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात्। यत्रैव रङ्गपतिना बहुमानपूर्वम् निद्राळुनापि नियतम् निहिताः कटाक्षाः प्रायेण देवि भवती व्यपदेशयोगात्। गोदावरी जगदिदम् वयसा पुनीते यस्याम् समेत्य समयेषु चिरम् निवासात्। भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः नागेशयः सुतनुपक्षिरतः कथम् ते जातः स्वयं वरपतिः पुरुषः पुराणः। एवम् विदाः समुचितम् प्रणयम् भवत्याः। सन्दर्शयन्ति परिहासगिरः सखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौळेः। हित्वा भुजान्तरगतामपि वै जयन्ती पत्युस्तवेश्वरिमितः प्रतिघातलोलाः। बर्हातपत्ररुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयङ्गमापि। रागान्वितापि ललितापि गुणोत्तरापि मौलिस्रजा तव मुकुन्द किरीटभाजा। गोदे भवत्यधरिता खलु वै जयन्ती त्वन्मौळिदामनि विभो शिरसा गृहीते। स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वना मधुलिहो विदधुः स्वयं ते। स्वायंवरम् कमपि मङ्गलतूर्यघोषम् विश्वायमान रजसा कमलेन नाभौ। वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे। धत्तेन तेन शिरसा तव मौळिमालाम् चूडापदेन परिगृह्य तवोत्तरीयम्। मालामपि त्वदडहैरधिवास्य दत्ताम् प्रायेण रङ्गपतिरेष बिभर्ति गोदे। सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमगिरः स्वयमुत्तमाङ्गैः। यम् सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः। सोऽपि त्वदीयकुटिलालकवासिताभिः धन्ये समस्तजगताम् पितुरुत्तमाङ्गे। त्वन्मौळिमाल्यभरसंवरणेन भूयः इन्दीवरस्रजमिवातदधि त्वदीयानि। आकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात्। अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधे रसिकास्त्रिलोकीम्। न्यूनाधिकत्वसमता विषयैर्विवादैः दूर्वादळप्रतिमया तव देहकान्त्या। गोरोचना रुचिरया च रुचेन्दिरायाः आसीदनुज्झितशिखावळकण्ठशोभम्। माङ्गल्यदम् प्रणमताम् मधुवैरिगात्रम् अर्च्यम् समर्च्य निगमैर्निगमप्रसूनैः। नाथम् त्वया कमलया च समेयिवांसम् मातश्चिरम् निरविशन्निजमाधिराज्यम्। मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थम्। रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवती यदि तत्र नासीत्। प्रायेण देवि वदनम् परिवर्तितम् स्यात्। गोदे गुणैरपरयन् प्रणतापराधान् भ्रूक्षेपयेव तव भोगरसानुकूलः। कर्मानुबन्धिबलदानरतस्य भर्तुः स्वातन्त्र्यदुर्यसनमर्मविदानिदानम्। रङ्गे तटिद्गुणवतो रमयैव गोदे कृष्णाम्बुदस्य घटिताम् कृपया सुवृष्ट्या। दौर्गत्य दुर्विषविनाशसुधा नदीम् त्वाम् सन्तः प्रपद्य शमयन्त्यचिरेण तापान्। जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदम् भवत्याः। वात्सल्यनिर्भरतया जननी कुमारम्। स्तन्येन वर्धयति दष्टपयोधरापि। शतमकमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः। अलकविनिहिता विस्रग्भिराकृष्टनाथा विलसद् हृदि गोदा विष्णुचित्तात्मजानः। शतमकमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः। अलकविनिहिताभिस्रग्भिराकृष्टनाथा विलसद् हृदि गोदा विष्णुचित्तात्मजानः। इति विकसितभक्तेरुत्थिताम् वेङ्कटेशात् बहुगुणरमणीयाम् वक्ति गोदास्तुतिम् यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः। चरणकमलसेवाम् शाश्वतीमभ्युपैष्यन्। इति विकसितभक्तेरुत्थिताम् वेङ्कटेशात् बहुगुणरमणीयाम् वक्ति गोदास्तुतिम् यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः। चरणकमलसेवाम् शाश्वतीमभ्युपैष्यन्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।